नमो भगवते वासुदेवाय। श्रीशुक उवाच तत्र भगवतः साक्षाद्यज्ञलिङ्गस्य विष्णोर्विक्रमतो वामपादाङ्गुष्ठनखनिर्भिन्नोर्ध्वाण्डकटाः विवरेणान्तः प्रविष्टा। या बाह्यजलधारा तच्चरणपङ्कजावने जनारुण किञ्जल्कोपरञ्जिताखिलजगदघमलापहोपस्पर्शनामला। साक्षाद्भगवत्पदीत्यनुपलक्षितवचोऽभिधीयमानातिमहता कालेन युगसहस्रोपलक्षणेन दिवो मूर्धन्यवततारयत्तद्विष्णुपदमाहुः। यत्र हवाववीरौ व्रत औत्तानपादिः परमभागवतोऽस्मत्कुलदेवताचरणारविन्दोदकमिति यामनुसवनमुत्कृष्यमाण भगवद्भक्तियोगेन दृढं क्लिद्यमानान्तर्हृदया औत्कण्ठ्यविवशामीलितलोचनयुगलकुड्मलविगलितामलबाष्पकलयाभिव्यज्यमानरोमपुलककुलकोऽधुनापि परमादरेण शिरसा बिभर्ति। ततः सप्तऋषयस्तत्प्रभावाभिज्ञायान्ननु तपस आत्यन्तिकी सिद्धिरेतावती भगवति। सर्वात्मनि वासुदेवेऽनुपरत भक्तियोगलाभेनैवोपेक्षितान्यार्थात्मगतयो मुक्तिमिवागतां मुमुक्षवजिव स बहुमानमद्यापि जटाजूटैरुद्वहन्ति। ततोऽनेकसहस्रकोटिविमानानीकसङ्कुलदेवयानेनावतरन्तीन्दुमण्डलमावार्य ब्रह्मसदने निपतति। तत्र चतुर्धा भिद्यमाना चतुर्भिर्नामभिश्चतुर्दिशमभिस्पन्दन्ति। नदनदीपतिमेवाभिनिविशति सीतालकनन्दा चक्षुर्भद्रेति। सीता तु ब्रह्मसदनात् केसराचलादिगिरिशिखरेभ्योऽधोऽधः प्रस्रवन्ती। गन्धमादनमूर्धसु पतित्वान्तरेण भद्राश्ववर्षं प्राच्यान् दिशि क्षारसमुद्रमभिप्रविशति। एवं माल्यवच्छिखरान्निष्पतन्ते ततोऽनुपरतवेगा केतुमालमभिचक्षुः। प्रतीच्यान् दिशि सरित्पतिं प्रविशति। भद्रा चोत्तरतो मेरुशिरसो निपतिता गिरिशिखराद्गिरिशिखरमतिहाय शृङ्गवतः। शृङ्गादवस्यन्दमाना उत्तरांस्तु कुरूनभितवुदीच्यान् दिशि जलधिमभिप्रविशति। तथैवालकनन्दा दक्षिणेन ब्रह्मसदनाद् बहूनि गिरिकूटान्यतिक्रम्य हेमकूटाद्धैमकूटान्यतिरभसतररंहसालुठयन्ति। भारतमभिवर्षन् दक्षिणस्यां दिशि जलधिमभिप्रविशति। यस्यां स्नानार्थं चागच्छतः पुंसः पदे पदेष्वमेधराजसूयादीनां फलं न दुर्लभमिति। अन्ये च नदा नद्यश्च वर्षे वर्षे सन्ति। बहुशोमेर्वादिगिरिदुहितरः शतशः। तत्रापि भारतमेव वर्षं कर्मक्षेत्रमन्यान्यष्टवर्षाणि स्वर्गिणाम्। पुण्यशेषोपभोगस्थानानि भौमानि स्वर्गपदानि व्यपदिशन्ति। येषु पुरुषाणामयुतपुरुषायुर्वर्षाणां देवकल्पानां नागायुतप्राणानां वज्रसंहननबलवयोमोदप्रमुदितमहासौरतमिथुनव्यवायापवर्गवर्षधृतैकगर्भकलत्राणां
तत्र तु त्रेतायुगसमः कालो वर्तते यत्र ह देवपतयः स्वैर्गणनायकैर्विहितमहार्हणाः सर्वर्तु कुसुमस्तबकफलकिसलयः श्रियानम्यमानविटपलताविटपिभिः उपशुम्भमानरुचिरकाननाश्रमायतनवर्षगिरिद्रोणीषु तथा चामलजलाशयेषु विकचविविधनववनरुहामोदमुदितराजहंसजलकुक्कुटकारण्डवसारसचक्रवाकादिभिः मधुकरनिकराकृतिभिरुपकूजितेषु जलक्रीडादिभिर्विचित्रविनोदैः सुललितसुरसुन्दरीणां कामकलिलविलासहासलीलावलोकाकृष्टमनोदृष्टयः स्वैरं विहरन्ति नवस्वपि वर्षेषु भगवान्नारायणो महापुरुषः पुरुषाणां तदनुग्रहायात्मतत्त्वव्यूहेनात्मनाद्यापि सन्निधीयते इलावृते तु भगवान् भव एक एव पुमान्न ह्यन्यस्तत्रापरो निर्विशति भवान्याश्चापनिमित्तज्ञो यत्प्रवेक्ष्यतस्त्रीभावस्तत्पश्चाद्वक्ष्यामि भवानीनाथैस्त्रीगणार्बुदसहस्रैरवरुध्यमानो भगवतश्चतुर्मूर्तेः महापुरुषस्य तुरीयान्तामसीं मूर्तिं प्रकृतिमात्मनः सङ्कर्षणसंज्ञामात्मसमाधिरूपेण सन्निधाप्यैतदभिगृह्णन् भव उपधावति। श्रीभगवानुवाच ॐ नमो भगवते महापुरुषाय सर्वगुणसङ्ख्यानायानन्ताय व्यक्ताय नम इति। भजे भजन्यारणपादपङ्कजं भगस्य कृत्स्नस्य परम्परायणं भक्तेष्वलं भावितभूतभावनं भवापहन्त्वा भवभावमीश्वरम् न यस्य मायागुणचित्तवृत्तिभिर्निरीक्षतो ह्यण्वपि दृष्टिरज्यते ईशे यथा नोजितमन्युरंहसां कस्तन्न मन्येत जिगीषुरात्मनः असदृशो यः प्रतिभाति मायया क्षीवेव मध्वासवताम्रलोचनः न नागबद्धोऽर्हण ईशिरे ह्रिया यत्पादयोः स्पर्शनधर्षितेन्द्रियाः यमाहुरस्य स्थितिजन्मसंयमं त्रिभिर्विहीनं यमनन्तमृषयः न वेदसिद्धार्थमिव क्वचित् स्थितं भूमण्डलं मूर्धसहस्रधामसु यस्याद्य आसीद्गुणविग्रहो महान् विज्ञानधिष्णो भगवानजः किल यत्सम्भवो हन्त्रिवृता स्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे एते वयं यस्य वशे महात्मनस्थिताः शकुन्ता इव सूत्रजन्त्रिताः महानहं वैकृततामसेन्द्रियाः सृजाम सर्वे यदनुग्रहादिदम् यन्निर्मितां कर्ह्यपि कर्मपर्वणीं मायां जनोऽयं गुणसर्गमोहितः न वेदनिस्तारणयोगमञ्जसा तस्मै नमस्ते विलयोदयात्मने। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे सप्तदशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।